नवीनमाधुरी धुरीण भक्तिजातचातका सुनन्दनन्दनाङ्गसङ्गरागरञ्जिता हिता धुनोतु मे मनोमलं कलिन्दनन्दिनी सदा कलिन्दनन्दिनी सदा कलिन्दनन्दिनी सदा धुनोतु मे मनोमलं कलिन्दनन्दिनी सदा धुनोतु मे मनोमलं कलिन्दनन्दिनी सदा धुनोतु मे मनोमलं कलिन्दनन्दिनी सदा। विभिन्न संकलनैः सह अद्यतनस्य विशेष प्रसारणस्य निर्धारितावधिः साम्प्रतं पूर्णतां प्राप्नोति। वार्तावल्याः कथं आसीत् अंकविशेषः एषः इत्येतस्मिन् सन्दर्भे प्रदर्श्यमानेषु संकेतस्थलेषु अवश्यं प्रतिस्पन्दनानि प्रेषयन्तु इति निवेदयामः। आगामिनि अंके नवीन विषयैः नवोर्जया च समं भवद्भिः साकं पुनर्मेलनं भवेत् इत्थं हि कामयमानाः गमनार्थम् अनुमतिं काङ्क्षामहे। नमो नमः। श्री यमुनाय नमो नमः। श्री यमुनाय नमो नमः। श्री यमुनाय नमो नमः। श्री यमुनाय